अस्य व्याख्यानस्य प्रथमसत्रे अनुसन्धानम् इति पदं स्वीकृत्य विस्तरेण चर्चा कृता। अनुसन्धानम् इति पदं रिसर्च इति पदं पुनश्च तत्सम्बद्धानि यावन्ति पदानि सन्ति तेषां सर्वेषामपि पदानाम् अध्ययनं करणीयमिति भवतां पाठ्यक्रमेपि अस्ति इत्यतः तेषां सर्वेषामपि पदानां विषये अस्माभिः चर्चा कृता। अत्र अनपेक्षितं किमपि नास्ति। अनुसन्धानपद्धतिः इति यत् पत्रं भवतां प्राक्शोधपाठ्यक्रमे षाण्मासिके पाठ्यक्रमे वर्तते, तं पाठ्यक्रमम् अथवा तत् पत्रं यदि मनाक् अवलोकयन्ति तर्हि विज्ञातुं प्रभवन्ति अत्र यावन्तः विचाराः उपस्थाप्यन्ते अथवा व्याख्यानरूपेण प्रस्तुतीक्रियन्ते ते सर्वेपि विषयाः पूर्णरूपेण भवतां पाठ्यक्रमेण सम्बद्धाः एव वर्तन्ते। ह्यः अस्माभिः सर्वेषामपि पदानां विषये व्याकरणदृष्ट्या आधुनिकदृष्ट्या च अध्ययनं कृतं। पुनश्च अन्ततो गत्वा अस्माभिः अनुसन्धानम् इत्येव पदं रूढौ अस्ति पुनश्च प्रसिद्धमस्ति इत्यतः अनुसन्धानम् इत्येव पदं भवतु इति अस्माभिः स्वीकृतम्। यः अनुसन्धानं करोति सः अनुसन्धाता, अनुसन्धात्री वा, सः अनुसन्धाता शोधकः भवति, संशोधकः भवति, परिशीलकः भवति, अनुशीलकः भवति, गवेषकः भवति, समालोचकः भवति, ध्याता भवति इति वक्तुं शक्यते। तन्नाम अनुसन्धानकर्मणि परिशीलनस्य, अनुशीलनस्य, समीक्षणस्य, समालोचनस्य, ध्यानस्य निर्दिष्टस्य विषयविशेषस्य स्वशास्त्रे आवश्यकता भवति इत्यतः सर्वेषामपि पदानाम् आवश्यकता अनुसन्धानकर्मणि वर्तते। किमपि पदं असम्बद्धम् इति वक्तुं न शक्यते, परन्तु सत्सु बहुषु पदेषु अनुसन्धानम् इति पदं रिसर्च इति पदस्य पर्यायरूपेण अस्माभिः संस्कृतभाषायां संस्कृतवाङ्मये आधिक्येन स्वीक्रियते। बहुषु विश्वविद्यालयेषु इदमेव पदम् आधिक्येन स्वीकृतमपि वर्तते, तदपि मया परिशीलितम्। विशेषः नाम वयं तु केन्द्रीय संस्कृत विश्वविद्यालयस्य अधीनस्थे एकस्मिन् परिसरे प्राक्शोधपाठ्यक्रमं तत्र पठन्तः स्मः, अधीयानाः स्मः। न केवलम् अस्य विश्वविद्यालयस्य अपि तु सर्वेषामपि विश्वविद्यालयानां प्राक्शोधपाठ्यक्रमः मया दृष्टः। सर्वत्रापि प्रायः पाठ्यक्रमः समानः एव वर्तते। जगन्नाथ विश्वविद्यालयस्य भवतु, तिरुपतिस्थ राष्ट्रीय संस्कृत विश्वविद्यालयस्य भवतु, संपूर्णानंद संस्कृत विश्वविद्यालयस्य भवतु, LBS अथवा लाल बहादुर शास्त्री राष्ट्रीय विश्वविद्यालयः अस्ति संस्कृत विश्वविद्यालयः, तस्य वा भवतु, इतरेषां विश्वविद्यालयानामपि तत्र सेंट्रल यूनिवर्सिटी हैदराबाद मोनाली महोदया तत्रैव शोधकार्यं कृतवती। अहं तु सामान्य विश्वविद्यालयानामपि शोधप्रबन्धस्य प्रारूपं, शोधपत्रस्य प्रारूपं गतवर्षे दृष्टवान्। अत्रैव प्राक्शोधपाठ्यक्रमे विस्तरेण अस्माभिः तद्विषये चर्चा अपि कृता आसीत्। अतः एतेषु विषयेषु भवद्भिः अवश्यं ध्यानं देयम्। अनुसन्धाता इत्युक्ते अत्र भवितुमर्हति। यदा अनुसन्धानकार्यं सम्पादयति कश्चित् तदानीं सः विद्यावारिधिः इति उपाधिं प्राप्स्यति। तन्नाम विद्यावारिधिः इत्युपाधिलाभाय भवन्तः अनुसन्धानकार्यं सम्पादयन्ति। तत्पूर्वाङ्गत्वेन भवतां प्राक्शोधपाठ्यक्रमः वर्तते। यद्यपि ये आचार्यस्तरे किमपि शास्त्रम् अधीत्य समागच्छन्ति अत्र प्राक्शोधपाठ्यक्रमे, तेषां तु अनुसन्धानपद्धतिविषये अधिकं ज्ञानं न भवति। यतोहि अनुसन्धानेन सम्बद्धं पत्रं तत्र नास्ति।
साहित्यशास्त्रे व्याकरणशास्त्रे अन्येषु दर्शनेषु वा इदं पत्रं नास्ति, परन्तु एम्फिल् मध्ये पुनश्च एम्एड् मध्ये अनुसन्धानेन सम्बद्धं पत्रं वर्तते इत्यतः यावन्तः शिक्षाचार्याः अथवा विशिष्टाचार्याः अत्र वर्तन्ते भवतां समूहे, ते कदाचित् अनुसन्धानम् इति पत्रेण, अनुसन्धानपद्धतिः इति पत्रेण सम्बद्धाः अथवा ज्ञानिनः, पूर्वज्ञानिनः स्युः। शिष्टानां तु इदं पत्रं नूतनमेव अस्तु। इदानीं गतदिने अस्माभिः एतावन्ति पदानि परिशीलितानि: अनुसन्धानम्, अनुशीलनम्, अनुशासनम्। वस्तुतः अनुशासनम्, अनुशासिता इत्युक्ते शिक्षकः एव। वेदानुशासनसमं गुरुशासनमिष्यते इति व्यासः। अतः अनुशासनम् इत्यस्य आज्ञा, अनुशासनस्य आवश्यकता अनुसन्धानकर्मणि अपि वर्तते। यतः अनुशासनम् इत्यस्य कंट्रोल इत्यपि अर्थः वर्तते। अनुसन्धानकार्यम् अस्माभिः कंट्रोल्ड सिचुएशन मध्ये एव क्रियते। यथा अस्माकं पूर्वजाः अनुसन्धानकार्यं सम्पादयन्ति स्म तथा वयं न कुर्मः। वयं तु एकस्य निर्दिष्टस्य विश्वविद्यालयस्य अधीने निर्दिष्टे काले निर्दिष्टस्य मार्गदर्शकस्य अधीने स्थित्वा वयं अनुसन्धानकार्यं कुर्मः। अतः अस्माकं सर्वविधकार्याणि नियन्त्रितानि भवन्ति, अनुशासितानि भवन्ति। परिशीलनस्य महती आवश्यकता भवति अनुसन्धात्रे। समीक्षणमिति समीक्षणात्मकम् अध्ययनम् इति एकः विषयः अग्रे तत्र अस्माकं पाठ्यक्रमे वर्तते। तदानीम् अहं विस्तरेण चर्चां करिष्यामि। संशोधनम् इति पदम् आचार्यैः ह्यः पाठनावसरे उक्तं। बहुषु आधुनिकविश्वविद्यालयेषु संशोधनविभागः, रिसर्च डिपार्ट्मेंट इत्यस्य कृते संशोधनविभागः इत्येव नामकरणं कृतं वर्तते। विशेष्य दक्षिणभारते शोध इति प्रयोगः, अनुसन्धानम् इति प्रयोगः उत्तरभारते प्रसिद्धं वर्तते। प्रसिद्धिः तत्र कारणं भवति। परन्तु प्राचीनकाले कुत्रापि संशोधनम् इति वा अनुसन्धानम् इति वा प्रयोगः सामान्यतः नास्ति। तर्हि किम् आसीत् इति अद्य वयं ज्ञास्यामः। एवमेव समालोचनम् इति इदं पदम् अनुसन्धानम् इत्यस्मात् पदात् परं किञ्चित् रुचिरमिव भाति। कारणं तत्र उपसर्गद्वयं वर्तते। सम् आ इति उपसर्गद्वयं लोचर्दर्शने धातुः ल्युट् प्रत्ययः सम्यक् आलोचनम् इति, सुचिन्तनम् इति। यदा अनुसन्धानसमस्यायाः चयनं करोति तदानीं समालोचनस्य आवश्यकता, महती आवश्यकता वर्तते। अन्यथा वर्षत्रयसाध्यम् अनुसन्धानकार्यं कर्तुं सः न प्रभवति। वर्षपञ्चकं, वर्षचतुष्टयं, कदाचित् 10 वर्षाण्यपि भवन्ति। किमर्थम् इत्युक्ते समालोचनस्य अभावः। मार्गदर्शकैः सह समालोचनस्य महती आवश्यकता भवति अनुसन्धानसमस्यायाः चयनावसरे। तन्नाम अनुसन्धानस्य शीर्षकस्य, टाइटल ऑफ द रिसर्च अथवा सेलेक्शन ऑफ द प्रॉब्लम इति शिक्षाशास्त्रिणः वदन्ति। तद्विषये यदा शैक्षिकम् अनुसन्धानम् इति यदा विषयं यदि आवश्यकता अस्ति तर्हि अहं प्रस्तुतीकरोमि, तदानीं वयं तद्विषये चर्चां कर्तुं शक्नुमः। गवेषणा इत्यत्र केनचित् ह्यः एकः प्रश्नः अपि कृतः, तत्र अभिधेयार्थः स्वीकर्तव्यः वा लाक्षणिकः वा इति। प्रायः प्रकरणवशादर्थः गृह्यते अस्माभिः इत्यतः अत्र गवेषणम् इत्यस्यापि वयं गोः अन्वेषणम् इत्यर्थेन डिस्कवरी इत्यर्थः। गवेषणस्य कार्यम् अपि क्वचित् भवति। हिस्टोरिकल रिसर्च मध्ये ऐतिहासिकम् अनुसन्धानम् इति यत्र भवति, विशिष्य ऐतिहासिकम् अनुसन्धानं सामान्यतः शिक्षाशास्त्रिणः आधिक्येन कुर्वन्ति, हिस्टोरिकल रिसर्च इति। अन्येपि सामान्यविषयेषु सामाजिकम् अध्ययनमिति सोशियल स्टडीज मध्ये हिस्टोरिकल मेथड अत्यन्तं प्रसिद्धं भवति। तत्र तु गवेषण अथवा गवेषणम् इत्यस्य अन्वेषण कारयिता इत्यर्थेन अन्वेषणकर्ता इत्यर्थेपि प्रयोगः भवति। यथा अस्माभिः शास्त्रेषु प्रकरणवशात् अर्थः गृह्यते,
हरिः वनम् अधिशेते इत्यस्य अर्थः अन्यः, हरिः वैकुण्ठम् अधिशेते इत्यस्य अर्थः अन्यः। हरिः गगनमण्डले विभाति इत्यस्यापि अर्थः अन्यः भवति। हरिशब्दस्य सूर्यः, वानरः, विष्णुः इति, इन्द्रः इति एवं बहवः अर्थाः वर्तन्ते। एवमेव सैन्धवमानयेति शास्त्रे तत्र महती चर्चा भवति। भोजनप्रकरणे सैन्धवं नाम लवणमित्यर्थः, युद्धप्रस्थानप्रकरणे सैन्धवशब्दस्य अश्वः इत्यर्थः। एवम् अत्र प्रकरणवशादर्थः स्वीकर्तव्यः। एवमेव अध्ययनम् इत्यर्थः। अध्ययनं नाम स्टडी इत्येव वयं स्वीकुर्मः। सामान्यतः अध्ययनस्य महती आवश्यकता भवति। तर्हि कस्य अध्ययनं करोति इत्युक्ते सम्बद्धस्य साहित्यस्य अध्ययनं करोति अनुसन्धाता। अनुसन्धाता नाम भवन्तः सर्वे। उदाहरणार्थं मीमांसाशास्त्रे कस्मिंश्चित् ग्रन्थविशेषे भाट्टकौस्तुभम् अधिकृत्य कश्चित् अनुसन्धानकार्यं करोति, तर्हि तत्सम्बद्धाः यावन्तः ग्रन्थाः सन्ति तेषां सर्वेषाम् अपि अध्ययनं तेन कर्तव्यमेव भवति। मीमांसाशास्त्रस्य इतिहासोऽपि तत्र अध्येतव्यः एव भवति। तर्हि तेषाम् उल्लेखः तेन स्वीये शोधप्रबन्धे कर्तव्यः भवति। रिव्यू ऑफ रिलेटेड लिटरेचर इति शब्दस्य प्रयोगः भवति। सम्बद्धस्य साहित्यस्य अध्ययनं सामग्री संकलनम् इति उच्यते। एवम् आङ्ग्लभाषायां रिसर्च इति यः शब्दः प्रयुज्यते तस्यापि अर्थः, परिभाषाः द्वित्राः। वेब्स्टर् डिक्शनरी मध्ये, कैम्ब्रिड्ज डिक्शनरी मध्ये, अन्यत्र च ये प्रयुक्ताः सन्ति तेषां विषये अस्माभिः चर्चा कृता आसीत्। श्रूयते खलु? हरि ओम्। जी सर। जी सर। दृश्यते वा इदानीं स्पष्टतया? हाँ जी जी सर। अस्तु। शोधकार्यम् अथवा अनुसन्धानं जिज्ञासा प्रवृत्तेः सन्तुष्टिं सम्पादयति। वयं दर्शनम् इत्यस्य प्रयोगं कुर्मः। फिलासफी इत्यर्थे दर्शनम् इत्यस्य प्रयोगं कुर्मः। दर्शनस्य प्रादुर्भावः कथम् अभवत् इत्युक्ते जिज्ञासा एव कारणम् इति उच्यते। तत्र कस्त्वं कोऽहं कुत आयातः, कामे जननी को मे तातः इति प्रश्नोपनिषत् इति काचित् उपनिषदपि वर्तते, भवन्तः जानन्ति। एवमेव प्रश्नोत्तरविधिः इति पाश्चात्यदेशेषु प्रसिद्धः वर्तते। साक्रेटिस् महोदयस्य प्रश्नोत्तरविधिः इति। अस्यैव विधेः जिज्ञासाविधिः इत्यपि नामान्तरं वर्तते। प्रश्नं पृच्छति स्म। यः कोऽपि तत्र आगच्छति प्रश्नं पृच्छति स्म। आत्मा अस्ति वा, आत्मनः वर्णः अस्ति वा, रूपम् अस्ति वा, आत्मा कीदृशः, आत्मा एकः वा अनेकः वा, एवं प्रश्नरूपेण प्रश्नोत्तररूपेण जिज्ञासायाः उपशमः भवति स्म। एवम् अनुसन्धानेन अस्माकं जिज्ञासाप्रवृत्तेः तुष्टिः भवति। ध्वनेः भेदम् अधिकृत्य साहित्यशास्त्रे कश्चन अनुसन्धानकार्यं कर्तुम् इच्छति, तर्हि सः ध्वनेः शताधिकान् भेदान् स्वीकृत्य अध्ययनं कृत्वा कमपि नूतनं प्रकारान्तरमपि परिकल्पयितुं शक्नोति। एवञ्च ध्वनेः भेदान् अधीत्य कमपि नूतनं प्रकारम् अपि आविष्कर्तुं प्रभवति। एवमेव अलङ्कारस्य विभिन्नानाम् अलङ्काराणाम् अध्ययनं कृत्वा अलङ्कारस्य प्रकारेषु प्रकारान्तरमपि परिकल्पयितुं शक्नोति। शताधिकाः अलङ्काराः प्रसिद्धाः सन्ति। एषः सर्वालङ्कारविलक्षणस्य कश्चन नूतनस्य कस्यचित् नूतनस्य अलङ्कारस्य आविष्कारमपि कर्तुं शक्नोति, जिज्ञासायाः पूर्तिमपि कर्तुं शक्नोति। एवञ्च शोधकार्यस्य उद्देश्यं भवति जिज्ञासायाः पूर्तिः, बौद्धिकानन्द अवाप्तिः। बौद्धिकानन्दावाप्तये शोधकार्यं क्रियते। व्यक्तेः बौद्धिकपक्षस्य विकासः अनुसन्धानेन सम्भवति।
शारीरिकविकासः, मानसिकविकासः, आध्यात्मिकविकासः, भौतिकविकासः, सामाजिकविकासः इति एवं सर्वाङ्गीणविकासः इति नोच्यते। अत्र विकासः एकमुखः भवति सामान्यतः, पुनश्च एकव्यक्तिकेन्द्रितः भवति अस्माकं एकव्यक्तिकेन्द्रितं भवति अस्माकम् अनुसन्धानम्। उदाहरणार्थं दीप्तिश् यस्मिन् विषये अनुसन्धानकार्यं करोति तद्विषये प्रज्ञा अनुसन्धानकार्यं न करोति। शरण्यस्य अनुसन्धानस्य समस्या अथवा विषयः ततः पूर्णरूपेण भिन्नः एव भवति। वस्तुनिष्ठं तथ्यं व्यक्तिविशेषः अत्र करोति। यद्यपि अनुसन्धानकार्यं व्यक्तिनिष्ठं भवति, परन्तु तेन प्रस्तुतीक्रियमाणं तथ्यं यद् भवति तद् वस्तुनिष्ठं भवति। पूर्वाग्रहाणां निराकरणं, पूर्वाग्रहाणाम् उपचारश्च अनुसन्धानकार्येण भवितुमर्हति। तर्हि अनुसन्धानकार्यं पर्सनल भवति, व्यक्तिशः क्रियते अनुसन्धानकार्यम्। इदानीं प्रश्नः भवति, अनुसन्धानकार्ये वयं ज्ञानं कथं प्राप्नुमः इति। अनुसन्धानेन ज्ञानं लभ्यते, अनुसन्धानेन बौद्धिकविकासः भवति इत्युक्ते अस्माकं यानि ज्ञानेन्द्रियाणि सन्ति, चक्षुश्रोत्रघ्राणरसनात्वक् इति पञ्च यानि ज्ञानेन्द्रियाणि सन्ति, तेषां द्वारैव खलु ज्ञानं भवति इति कश्चित् वदेत्। किमर्थम् इयं प्रक्रिया आश्रयणीया, किमर्थम् अनुसन्धानकार्यं सम्पादनीयम् इति कदाचित् प्रश्नः। हम सामान्य जीवन में ज्ञान प्राप्ति के लिए 5 ज्ञान इंद्रियों यानी व्यक्तिगत अनुभव पर आश्रित होते हैं, परंतु इनकी अपनी एक सीमा है। सेंसस आर द गेटवेज ऑफ नॉलेज इति उच्यते। ज्ञानेन्द्रियाणि ज्ञानस्य द्वाराणि इति कथ्यन्ते। तर्हि ज्ञानेन्द्रियाणां वयं ज्ञान प्राप्तुं शक्नुमः, परन्तु तद् ज्ञानं वस्तुनिष्ठं भवेत् इति नास्ति, व्यक्तिनिष्ठमपि भवितुमर्हति। यथोच्यते तत्र रामः पंपातटे स्थित्वा रामः पंपा सरोवरस्य पार्श्वे स्थितः रामः कथयति, पश्य लक्ष्मण पंपायां बकः परमधार्मिकः मंदं मंदं पदं धत्ते जीवानां हानिशंकया। हे लक्ष्मण, अत्र पंपा सरोवरे विद्यमानं बकपक्षिणं पश्यतु। एषः बकपक्षी मंदं मंदं पदन्यासं करोति, पदं विधत्ते। किमर्थं? पंपा सरोवरस्य तले विद्यमानाः ये जन्तवः सन्ति, मीनाः सन्ति, ते सर्वेपि कदाचित् पादाघातेन संपीडिताः भवेयुः। अतः बकपक्षी मंदं मंदं पंपा सरोवरे पादनिक्षेपं करोति इति वदति। कः? रामः। वस्तुतः बकपक्षी मंदं मंदं सरोवरे पादनिक्षेपणं जीवानां हानिशंकया न करोति। स तु सरोवरस्थाः मीनाः पादस्य निक्षेपणेन कदाचित् बकपक्षिणः आगमनं जानीयुः इति कृत्वा, यथा तेषां परिज्ञानं न भवेत् मीनानां, तथा मन्दं मन्दं गच्छति, अनन्तरं स्वचञ्चुना स्वाभीष्टं प्रियं मीनं गृहीत्वा खादति। अतः अस्माकं द्वाभ्यां लौकिकाभ्यां नेत्राभ्यां यद्वयं पश्यामः तत्र वस्तुनिष्ठता भवति इति वक्तुं न शक्यते। रामस्य तादृशी दृष्टिः आसीत्, सः उदारः आसीत्, सर्वेष्वपि सः सदैव पश्यति स्म, परन्तु अनुसन्धानकर्मणि एतद् न चलति। वस्तुनिष्ठस्य तथ्यस्य तत्र प्रतिपादनं कर्तव्यं भवति। केवलं गुणवर्णनं वा केवलं दोषोद्घाटनं वा अनुसन्धातुः कर्तव्यं नास्ति। अतः अस्माकं व्यक्तिगत अनुभवाः ये वर्तन्ते, अस्माकं ज्ञानेन्द्रियैः यत् ज्ञानं जायते तस्य अत्र मानदण्डत्वेन स्वीकरणं न क्रियते। अत्र मानदण्डरूपेण तेषां ग्रहणं नास्ति। अतः ज्ञानेन्द्रियाणां द्वारा यत् ज्ञानं लभ्यते तत् अनुसन्धानकर्मणि मानदण्डरूपेण वा अथवा आधाररूपेण वा अस्माभिः स्वीकर्तुं न शक्यते।
अतः वयं किं कुर्मः, अस्माकम् अनुसन्धानकार्यं यत् भवति तद् एकस्याः शैक्षिकसंस्थायाः अधीने औपचारिकरूपेण भवति। अस्माकं सर्वेषामपि अनुसन्धानम् औपचारिकं भवति। अस्माकम् अनुसन्धानस्य केन्द्रं यद् भवति तदपि औपचारिकं भवति, तन्नाम पूर्वनिर्दिष्टं भवति। यः कोऽपि गत्वा तत्र अनुसन्धानकार्यं कर्तुं न शक्नोति। अनुसन्धानम् इत्यस्य किञ्चित् औपचारिकं रूपम् अस्ति। अन्यथा तत्र उच्यते किल, एबीपी न्यूस्, आज तक, न्यूस् नेशन्, अनन्तरं जी न्यूस्, TV9 इत्यादयः आगत्य वयमपि इन्वेस्टिगेटर्स् स्मः, वयमपि रिसर्च् कुर्मः इति वदन्ति चेत् तेषां यद् रिसर्च् भवति तद् लो केटगरी मध्ये भवति, अत्यन्तम् अवरं भवति। अस्माकं यत् कार्यं भवति अत्यन्तम् उत्कृष्टं भवति, औपचारिकं च भवति, गवर्नमेंट फंडेड अपि भवति। अस्माकं सर्वकारीय अनुदानेन अस्माभिः क्रियमाणम् अनुसन्धानं भवति। पुनश्च अनुसन्धानस्य सम्पूर्णं उत्तरदायित्वं कालान्तरे संस्थायाः भवति। अनुसन्धानेन सम्बद्धस्य प्रबन्धस्य निर्माणात् परं, समर्पणात् परं तस्य सम्पूर्णं दायित्वं भवति तस्य औपचारिक केन्द्रस्य अथवा विश्वविद्यालयस्य भवति। ऑल राइट्स आर रिजर्व्ड इति ते एव वदन्ति। भवानपि तत्र स्वकीयं प्रबन्धम् आश्रित्य किमपि अन्यत्र प्रसारयितुं वा लेखितुं वा न प्रभवति विना अनुमतिं स्वीकृत्य एव भवद्भिः कर्तव्यं भवति। तर्हि TV9, आज तक, न्यूस् नेशन् इत्यादयः तस्य किं कार्यम् इत्युक्ते व्हाट डाटा टू कलेक्ट, कः दत्तांशः एकत्रीकर्तव्यः। मया पूर्वमेव उक्तं, डाटा इति शब्दस्य प्रयोगः अद्यत्वे क्रियते। डाटा इत्युक्ते कच्चा सामग्री इति चिन्तयतु, तत्सम्बद्ध कच्चा सामग्री, तन्नाम 500 पेज अथवा 5000 पेज एकत्रीकरोति इति चिन्तयतु। अनुसन्धानेन कश्चित् न्यायशास्त्रे अनुसन्धानकार्यं करोति इत्युक्ते सः न्यायशास्त्रेण सम्बद्धं सर्वमपि एकत्रीकरोति। 5000 पेज स्वीकरोति चेत् अग्रे कालान्तरे तत्र तस्य उपयोगाय 500 पेज एव भवति, सर्वम् उपयोगाय न भवति। तर्हि सः किं करोति इत्युक्ते डाटा अथवा विषयसामग्रीतः सः इन्फॉर्मेशन अथवा अपेक्षितं भागं अथवा अपेक्षितं पत्रम् अथवा पत्राण्येव स्वीकरोति। एकस्मात् पुस्तकात् स्वानुसन्धानेन सम्बद्धान् एव विचारान् एकत्रीकुर्वन् गच्छति। तर्हि एकस्मिन् पुस्तके विद्यमानाः सर्वेपि विषयाः तस्य कृते अनपेक्षिताः। मया पूर्वमेव उक्तं, ध्वनिभागः यदि अनुसन्धाने ध्वनिना सम्बद्धः विषयः साहित्यिकेन केनचित् अनुसन्धानकार्यार्थं स्वीकृतः चेत् ध्वनिसम्बद्धमेव भागं स्वीकरोति रसगङ्गाधरात्, ध्वन्यालोकात्। ध्वन्यालोके ध्वनिभागः इति विभक्तुं न शक्नुमः, तत्र भागत्रयमपि ध्वनिना सम्बद्धः एव वर्तते। अतः अन्येषु ग्रन्थेषु ध्वनिविचाराः ये सन्ति तान् विचारान् सः एकत्रीकरोति। साहित्यदर्पणात्, एवं अलङ्कारसर्वस्वात्, कदाचित् भामहोऽपि किमपि वदति चेत् अलङ्कारेष्वेव तेषां ध्वनिः। अलङ्कारवादिनः अथवा अलङ्कारप्रियाः ते अलङ्कारसम्प्रदायस्य प्रवर्तकाः भामहादयः। तर्हि डाटा स्वीकरोति, डाटातः इन्फॉर्मेशन स्वीकरोति, इन्फॉर्मेशन तः नॉलेज ज्ञानं लभ्यते, तदुत्तरं भवति प्रज्ञानम् अथवा किमुच्यते विज्डम इति शब्दस्य प्रयोगः। तर्हि डाटातः इन्फॉर्मेशन, इन्फॉर्मेशन तः नॉलेज, नॉलेज नाम दत्तांशात् स्वाभीष्टं विचारं स्वीकरोति, ततः तद्विषये तस्य ज्ञानं भवति, स्वीयं ज्ञानम् एकत्रीकरोति, संश्लेषयति, विश्लेषयति, तोलयति, तेन तद्विषये तस्य ज्ञानस्य विकासः भवति, प्रकृष्टं ज्ञानं प्राप्स्यति अनुसन्धाता। एवं कः दत्तांशः एकत्रीकर्तव्यः, कस्मात् भागात् स्वीकर्तव्यः, कुतः स्वीकर्तव्यः दत्तांशः, कथं स्वीकर्तव्यः, केन विधिना स्वीकर्तव्यः, हाउ टू कलेक्ट इट फ्रॉम, हाउ टू कलेक्ट इट, कथं सः दत्तांशः
स्वीकर्तव्यः। अत्र हौ टु कलेक्ट् इट् इत्यत्र विधिः आगच्छति। साक्षात्कारमुखेन एकत्रीकर्तव्यः वा, ग्रन्थालयदर्शनेन एकत्रीकर्तव्यः वा, यात्राविधिना विभिन्नानां प्राच्य शोध संस्थानां सर्वेक्षणेन, सर्वे मेथड सर्वेक्षणेन दत्तांशः एकत्रीकर्तव्यः वा, ग्रन्थालयानां दर्शनेन ग्रन्थालयेषु उपविश्य विभिन्नानां ग्रन्थानाम् एकत्रीकरणेन, ताडग्रन्थानां मात्रकाणां सम्पादनेन वा कथं दत्तांश एकैकस्य एकैकरीत्या भवति, अथवा तुलनां कृत्वा तेन दत्तांशः एकत्रीकर्तव्यः वा। महाभारतस्य रामायणस्य कस्मिंश्चित् अलङ्कारस्य विषये अध्ययनं करोति, लौकिकन्यायानां विषये अध्ययनं करोति, धर्मशास्त्रसम्बद्धाः विचाराः महाकाव्यद्वये कुत्र कुत्र वर्तन्ते उपवर्णिताः सन्ति इति यदि कश्चित् तौलनिकम् अध्ययनं कर्तुं शक्नोति चेत् तुलनामाध्यमेन सः दत्तांशम् एकत्रीकरोति। हौ टु कलेक्ट् इट्, हौ टु एनालैसिस्, हौ टु एनालैस् इट्, कथं विश्लेषणं कर्तव्यम्, एतावदेव कार्यमस्ति अनुसन्धाने, अन्यत् किमपि नास्ति। केन विधिना कथं दत्तांशः एकत्रीकर्तव्यः, केन निर्दिष्टविधिना निर्दिष्टरूपेण एकत्रीकृतस्य दत्तांशस्य विश्लेषणेन कश्चन निष्कर्षः प्राप्यते, रिजल्ट्, औट्पुट्, औट्कम् आगच्छति। तदेव सम्मरी इति उच्यते, सारांशः इति उच्यते। पञ्चमाध्याये सामान्यतः सर्वोऽपि अनुसन्धाता स्वानुसन्धानस्य सारांशम् उल्लिखति, सम्मरी भवति अथवा औट्पुट् भवति अथवा औट्कम्स् भवति। तर्हि विश्लेषणं कथं करोति इत्येतत् अत्यन्तं प्रधानं भवति। कदाचित् प्रधानस्यापि विषयस्य विश्लेषणं कर्तुं यदि असमर्थः भवति तर्हि तस्य महत्त्वं, अनुसन्धानस्यैव महत्त्वं गौणं भविष्यति। पुनश्च इदमपि अवश्यं भवद्भिः स्मर्तव्यं, भवन्तः यस्मिन् कस्मिन् वा शास्त्रे यस्मिन् कस्मिन् वा विषये अनुसन्धानकार्यं सम्पादयन्तु नाम, यदा भवतां वैवा भवति अथवा भवतां सेलेक्शन् भवति, टापिक् सेलेक्शन् अथवा सेलेक्शन् आफ् द प्राब्लम् इति, तदर्थम् एका समितिः उपविशति। भवतां गुरवः, अस्माकमपि गुरुतुल्याः ये त्रिपाठिवर्याः सन्ति, तेपि तत्र उपविशन्ति। तत्रापि भवद्भिः अत्यन्तं प्रभावोत्पादकरीत्या स्वीये शास्त्रे अनुसन्धानकार्यार्थं चितस्य विषयस्य महत्त्वमधिकृत्य सम्यगेव विश्लेषणं करणीयं भवति। नो चेत् सा समितिः, चयनसमितिः या भवति, शोधशीर्षकचयनसमितिः या भवति, सा समितिः तिरस्कुर्यात्, भवतां विषयमेव न्यक्कुर्यात्। अतः विश्लेषणं लिपिबद्धरूपेण मौखिकरूपेण उभयत्र, प्रबन्धलेखनावसरे लिपिबद्धरूपेण विश्लेषणं सम्यक् कर्तव्यम्। यदा साक्षात्काराः भवन्ति तस्मिन् सन्दर्भे भवद्भिः स्वशोधप्रबन्धस्य, शोधशीर्षकस्य, शोधमहत्त्वस्य विषये विश्लेषणं बहु सम्यक् करणीयं भवति। नो चेत् कदाचित् भवतां महत्त्वमेव, भवताम् अनुसन्धानस्य महत्त्वमेव न स्यात्। अतः एतद्विषयेपि भवतां ध्यानं स्यात्। एवञ्च वाट् डाटा टु कलेक्ट्, हू टु कलेक्ट् इट् फ्रम्, हौ टु कलेक्ट् इट्, हौ टु एनालैस् इट् इति प्रश्नाः ये भवन्ति, प्रश्नेष्वेव उत्तरं भवति। उत्तमः प्रश्नः यदि क्रियते चेत् तर्हि अर्धम् उत्तरं प्राप्तमेव भवति। प्रश्नेषु यदि उत्तमः प्रश्नः अस्ति इत्युक्ते तत्र अर्धम् उत्तरं सन्निहितं वर्तते इत्येव अर्थः। एवञ्च रिसर्च् स्कालर् इति यः भवति तस्य साम्प्रतिके आधुनिके युगे, कलियुगे वा अद्यत्वे वा न केवलं संस्कृतक्षेत्रे, सर्वेष्वपि क्षेत्रेषु एतत् कामन् भवति। डाटा कलेक्शन् सैन्स् अथवा जनरल फील्ड मध्ये डाटा कलेक्शन् इति, अथवा शिक्षा शास्त्रे अन्यत्र च डाटा कलेक्शन् इत्येव उच्यते। डाटा कलेक्शन्, डाटा एनालिसिस् इत्येव उच्यते। अयमेव शब्दः आधिक्येन प्रयुज्यते, न केवलं भारते अपि तु विदेशेष्वपि। सामान्य विश्वविद्यालयानां शोधप्रबन्धेष्वपि अयमेव शब्दः वर्तते। अतः ये शास्त्र विभागीयाः सन्ति तेषां भ्रान्तिः न भवतु। मूलविषयः स्वशास्त्रसम्बद्धः, मूलविषयः स्वशास्त्रसम्बद्धात् मूलविषयात् स्व अनुसन्धानेन सम्बद्धं विषयम् आदौ
पृथक्कृत्य स्वीकरोति। ततः परं तस्य विश्लेषणेन तस्य ज्ञानं भवति। एवं विभिन्नैः दत्तांशैः अथवा मूलविषयैः एकत्रीकृतेन ज्ञानेन कश्चन नूतनं ज्ञानं तस्य विकसितं भवति। नूतनं तथ्यं बहिरायाति। तस्य नूतनस्य तथ्यस्य अनुप्रयोगम् एप्लिकेशन् कुत्र कुत्र कर्तुं शक्नुमः इति सः विवृणोति चेत् तदेव भवति तस्य अनुसन्धानकार्यं। स एव विशेषः भागः भवति। अतः भवन्तः कुत्रापि अनुसन्धानकार्यं पश्यन्ति चेत् किं कुर्वन्ति इत्युक्ते झटिति चतुर्थे पंचमे अध्याये किमस्ति इति परिशीलयन्ति। यदि कुशलः परीक्षकः भवति तर्हि भवान् ग्रन्थारम्भे किं कृतवान्, कति श्लोकान् तत्र योजितवान्, कस्य कस्य देवस्य नमस्कारं कृतवान्, संस्कृतभाषायाः महत्त्वम् अधिकृत्य कति पुटानि लिखितवान्, भाषासु मुख्या मधुरा दिव्या गीर्वाणभारती इति लिखितवान् वा, इदं दतमः कृष्णं, यावन्तः श्लोकाः भवता आबाल्यात् प्राक्शास्त्रीतः कण्ठस्थीकृतः ते सर्वेपि श्लोकाः तत्र दृश्यन्ते इति परिशीलकः अथवा परीक्षकः जानाति इत्यतः प्रथमाध्याये द्वितीयाध्याये सः ध्यानमेव न वहति, साक्षात् चतुर्थाध्यायं प्रति प्रविशति। तत्र पश्यति भवान् कथं विश्लेषणं कृतवान्, भवतः शोधस्य सारभूतः भागः कः, किं लिखति, किं प्रतिपादयति, भाव्यानुसन्धातॄणां कृते भवता काः काः संसूचनाः दत्ताः सन्ति इति सः परिशीलयति। अतः भवतः महता प्रयासेन वर्षत्रये कृतस्य कार्यस्य परीक्षणम् अर्धघण्टाभ्यन्तरे कर्तुं प्रभवति परीक्षकः। अतः भवद्भिः इदं कार्यं सुचारुरूपेण कर्तव्यम्। यदि कुत्रापि अनादरः क्रियते अग्रे क्लेशः भविष्यति, सम्पूर्णः परिश्रमः नष्टः भविष्यति। अतः अत्यन्तं जागरूकतया भवद्भिः कार्यं सम्पादनीयं भवति। औपचारिकं कार्यम् इत्यतः भवद्भिः एतद्विषये ध्यानं देयं भवति। श्रूयते खलु? हरि ओम्। मोनाली मैडम, आवाज आ रही है? श्रूयते वदतु। आचार्याः नमांसि। नमस्कारः। आचार्याः सन्ति चेत् कदाचित् व्याख्यातुं क्लेशम् अनुभवामि। अन्तर्गुडगुडायते बहिर्वक्तुं न शक्यते इत्येषा स्थितिर्भवति। अस्तु। बहु सम्यक् व्याख्यानं भवता भवति। चिन्तितान् भवन्तः न सन्ति इति। अस्तु। गुरुशिष्यपरम्परा इति ह्यः अस्माभिः यदा चर्चा कृता, पूर्वम् अनुसन्धानम् इति वा रिसर्च् इति वा अथवा संशोधनं वा इति प्रयोगः एव नास्ति। अस्माकं पूर्वजाः ये केपि आसन्, ऋषयः, महर्षयः, सूत्रकाराः, भाष्यकाराः, टीकाकाराः, तैः अनुसन्धानकार्यं कृतं, परन्तु तदेव अनुसन्धानकार्यम् अस्माकं नास्ति। अस्माकम् अनुसन्धानकार्यम् अत्यन्तम् अवरं भवति, तेषाम् अपेक्षा अत्यन्तं निकृष्टं भवति अस्माकम् अनुसन्धानकार्यम् इति सर्वेपि तत्र शोधच्छात्राः, रिसर्च् स्कालर्स् अथवा शोधा शिक्षणाधिगम प्रक्रिया परंपरा इति कुत्रापि नास्ति। अद्यत्वे सर्वत्रापि शिक्षणाधिगम परंपरा अथवा शिक्षणाधिगम प्रक्रिया इति शब्दस्य इत्येषः शब्दः आधुनिकेषु संस्कृत विश्वविद्यालयेषु अपि आधिक्येन प्रयुज्यते। गुरुशिष्य परंपरा तु प्रायः कुत्रचिदेव पारंपरिक शिक्षण केन्द्रेष्वेव इदानीं परिदृश्यते। विश्वविद्यालयेषु अपि गुरुशिष्य परंपरायाः विषये अत्यधिकं महत्त्वं नैव कल्पितं शास्त्रे, परन्तु अस्माकं ये महर्षिणः अथवा ये गुरुकुलपद्धत्या ये अध्ययनं कृतवन्तः ते सर्वेपि जानन्ति गुरुशिष्य परंपरा आसीत्, न तु शिक्षणाधिगम परंपरा अथवा न तु शिक्षणाधिगम प्रक्रिया इति। अद्यत्वे तु टीचिंग लर्निंग प्रोसेसस् इति उच्यते। पूर्वं तु गुरुशिष्य प्रोसेसस् आसीत्। वैशिष्ट्यं नाम गुरुशिष्य परंपरा इति पदे गुरुः शिष्यः परंपरा इति पदत्रयम् अस्ति किल। तत्र गुरुः इति आदौ एव भवति, गुरुकेन्द्रितमेव आसीत्। परन्तु प्रथमं पदं त्यक्त्वा आधुनिकाः शिक्षणाधिगम प्रक्रिया इति कृत्वा तत्र अधिगन्तुः महत्त्वम् अस्ति, शिष्यस्य प्राधान्यं वर्तते इति किञ्चित् व्यतिरिक्तरूपेण वदन्ति। तस्य
तस्याः परम्परायाः अथवा तस्याः प्रक्रियायाः क्रियान्वयनेन यावन्तः लाभाः संवृत्ताः तावत्यः हानयः अपि अथवा तावन्तः दोषाः अपि सम्भूताः इति वक्तुं शक्यते। तद्विषये चिन्तयामः, अग्रे चर्चां करिष्यामः। गुरुशिष्यपरम्परा इति यः शब्दः वर्तते तत्र मया दर्शितम्, इदानीमपि मठेषु पाठशालासु गुरुशिष्यपरम्परा तु अविच्छिन्नरूपेण चलति। सदाशिवसमारम्भां शङ्कराचार्यं मध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् इति गुरुशिष्यपरम्परायामेव सम्प्रति शृङ्गगिरौ आदिशङ्कराचार्यैः प्रतिष्ठापितस्य आमनायपीठस्य ये पीठाध्यक्षाः सन्ति भारतीतीर्थस्वामिनः, तेषां शिष्याः जगद्गुरवः विधुशेखरभारतीस्वामिनः अपि वर्तन्ते। शिष्यस्वीकारः कृतः। अत्रत्या या गुरुशिष्यपरम्परा अस्ति अत्यन्तम् उत्कृष्टा अस्ति। प्रायः एतादृशी प्रशिक्षणव्यवस्था मया कुत्रापि न दृष्टा। तथा प्रशिक्षणव्यवस्था तत्र दृष्टा मया। अतः पूर्वं गुरुशिष्यपरम्परा इति इदानीं यथा ट्रेनिंग कॉलेज इति उच्यते, प्रशिक्षणसंस्थाः भवन्ति, यथा बीएड एमएड इत्याद्याः याः प्रशिक्षणसंस्थाः भवन्ति तत्र प्रशिक्षणव्यवस्था आसीत्। पूर्वं तु तथा नासीत्। ज्येष्ठः एव छात्रः कनिष्ठान् छात्रान् उद्बोधयति स्म। यदि सः ज्येष्ठः छात्रः कुत्रापि दोषं करोति कनिष्ठानां पाठनावसरे, तर्हि गुरुः दूरादेव उपविश्य पश्यति स्म, अवलोकयति स्म, परिष्करोति स्म। तर्हि तदानीन्तन या प्रणाली आसीत् उत्कृष्टा आसीत्। तर्हि गुरुशिष्यपरम्परा आसीत् इत्यतः अस्माकं सूत्रकाराः, अस्माकं भाष्यकाराः, अस्माकं वार्तिककाराः, अस्माकं टीकाकाराः यावन्तः सन्ति ते सर्वेपि अस्यामेव परम्परायाम् आगताः। ते कस्यचित् विश्वविद्यालयस्य अधीने स्थित्वा वर्षत्रये विद्यावारिधिः इत्युपाधिलाभाय अध्ययनं न कृतवन्तः। विद्यावारिधिः इति शब्दः न मया दृष्टः, परन्तु विद्यास्नातकः इति शब्दः तत्र दृष्टः। यदा सर्वेषु शास्त्रेषु अप्रतिहतगतिं सम्पाद्य कमपि नव्यं सिद्धान्तं वा तथ्यं वा प्रकटीकरोति, तत्तादृशाय प्राप्तशास्त्रजन्यधिप्रकर्षाय शिष्याय विद्यास्नातकः इति प्रयोगः कुत्रचित् मया दृष्टः। विद्यावारिधिः इति तत्र अद्यत्वे अस्माभिः प्रयोगः क्रियते। इदानीं प्रश्नः भवति गुरुशिष्यपरम्परा इति। तत्र उच्यते गुरुणा शोभते शिष्यः। यदि गुरुरेव नास्ति तर्हि शिष्यः ज्ञानं कथं वा प्राप्तुं शक्नोति? तर्हि गुरोः एव महत्त्वं दत्तम् अस्माकं पूर्वजैः। शिष्यस्य स्थानं गौणमासीत्, अतः प्राचीन शिक्षा अत्यन्तं कठोरा आसीत्, अत्यन्तं कठोरम् अनुशासनम् आसीत् इति तत्र ये शिबिरशिशवः भवन्ति शिक्षाशास्त्रिणः ते कदाचित् वदन्ति, परन्तु एतद् चिन्त्यमेव। तथा कुत्रापि नास्ति। शास्त्रेषु अथवा काव्येषु सुस्पष्टम् उक्तमस्ति गुरुणा शोभते शिष्यः, शिष्येणापि गुरुस्तथा, उभाभ्यां शोभते शाला, शालया शोभते पुरम् इति। यदि शिष्यः एव नास्ति चेत् गुरुः भित्तिं पाठयति वा? इदानीं शोधाध्येतारः न सन्ति चेत् अहं किं पाठयिष्यामि, कान् पाठयिष्यामि? तर्हि प्राचीने काले शिष्याणाम् अवहेलना कृता इति ये वदन्ति, तेषां संस्कृतज्ञानं वा शास्त्रज्ञानं वा नास्ति इत्येव मन्तव्यम्। उभाभ्यां गुरुणा शिष्यः, शिष्येण च गुरुः शोभते, उभाभ्यां शोभते शाला इत्युक्ते पाठशाला, विद्याशाला, गुरुकुलं, विश्वविद्यालयः। तर्हि यदि शिष्यः कस्यचित् मार्गदर्शने इदानीमपि यदि उत्कृष्टम् अनुसन्धानं करोति तर्हि शिष्यस्यापि प्रसिद्धिः भवति, तस्य मार्गदर्शकस्यापि गौरवम् अभिवर्धते। उभावपि यत्र यस्मिन् विश्वविद्यालये अथवा शालायाम् अनुसन्धानकार्यं सम्पादयन्ति तस्य विश्वविद्यालयस्य अथवा तस्याः शालायाः कीर्तिः वर्धते। यदा शालायाः कीर्तिः वर्धते परम्परया पुरस्यापि कीर्तिः वर्धते। पुरं नाम राष्ट्रम् इत्यर्थः। अत एव उच्यते गुरुणा शोभते शिष्यः, शिष्येणापि गुरुस्तथा, उभाभ्यां शोभते शाला, शालया शोभते पुरम् इति। वयं राष्ट्रे जाग्रयाम पुरोहिताः इति वैदिकमन्त्रः अपि
पुरस्य हितमिच्छति इति पुरोहितः। पुरोहितः नाम राष्ट्रसेवकः इत्यर्थः। तर्हि अस्माकं पूर्वजाः यावन्तः ऋषयः आसन्, महर्षयः आसन्, सूत्रकाराः आसन्, भाष्यकाराः आसन्, ते सर्वेपि राष्ट्रसेवकाः एव आसन्। तेषां सर्वेषामपि यदपि कार्यं वर्तते, सूत्राणां रचना वा भवतु, भाष्याणां रचना वा भवतु, सर्वमपि विशुद्धम् आसीत्। तैः उपाधिलाभाय अनुसन्धानकार्यं न कृतं। मयापि उपाधिलाभाय एव अनुसन्धानकार्यं कृतं, भवद्भिरपि उपाधिलाभाय एव अनुसन्धानकार्यं कृतं। तैस्तु केवलं शिष्यविनोदाय आध्यात्मिक उन्नतये अध्ययनं कृतम्, अनुसन्धानकार्यं कृतं। शिष्याणां चित्तविकासाय शिष्यचित्तापहारकाः इति उच्यते किल, बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः इति अत्यन्तं स्पष्टतया वदन्ति। एवं यदा वयं चतुर्वर्गफलप्राप्तिः सुखादल्पधियामपि तत्र वेदेषु अपि कदाचित् अध्ययनं दुष्करमिति कृत्वा पुराणानि काव्यानि रचितानि इति उच्यते। प्रभुसंहितत्वं, मित्रसंहितत्वं, कान्तासंहितत्वम् इति प्रयोगः वर्तते। अस्तु, शिष्याणां हिताय अस्माकं महर्षिभिः तत्र पुराणानि, अनन्तरं काव्यानि, शास्त्राणि, लौकिकानि अलौकिकानि शास्त्राणि अथवा लौकिकानि अलौकिकानि दर्शनानि रचितानि सन्ति। तर्हि अस्माकं प्राचीने काले अस्माकं यावन्तः शास्त्रज्ञाः आसन्, तेषां सर्वेषामपि अनुसन्धानकार्यं यदस्ति तत्तु प्यूर् रिसर्च् इति उच्यते। अनुसन्धानकार्यम् अथवा अनुसन्धानस्य प्रकारेषु सामान्यतः फंडमेंटल टाइप्स ऑफ रिसर्च इति यदा उच्यते अथवा मूलभूतम् अनुसन्धानम् इति यदा उच्यते, तदानीम् अस्माकं पूर्वजैः कृतानि यानि अनुसन्धानानि सन्ति तानि मूलभूतानि भवन्ति। यथा फाउंडेशन भवति तद्वत् मूलेन विना, मूलाधारशिलां विना भवनस्य निर्माणं भवितुं नार्हति। वयं तु तदेव मूलाधारं स्वीकृत्य विभिन्नाकारकाणि भवनानि इव विभिन्न विचारेषु वयं शोधकार्यं कुर्वन्तः स्मः। तर्हि अस्माकं यत् कार्यं भवति तद् अनुप्रयोगात्मकं भवति, अप्लैड् भवति। भिन्न भिन्न परिस्थितिषु, भिन्न भिन्न प्रसंगेषु तस्यैव अनुप्रयोगः। यत् कार्यं शास्त्रज्ञैः कर्तव्यम् आसीत् तत् कार्यं तैः कृतमेव। अतः वयम् इदानीं गत्वा पाणिनेः वा पतञ्जलेः वा कैटेगरी मध्ये वयम् अनुसन्धानकार्यं कृत्वा तत्र उपवेष्टुं न प्रभवामः। यतः अस्माकम् अनुसन्धानम् अप्लैड् भवति, अनुप्रयुक्तं भवति। अप्लैड् किं भवति इत्युक्ते मूलं सिद्धान्तम् आश्रित्य तत्सम्बद्धं विश्लेषणं वा विध्यन्तरेण वा प्रकारान्तरेण वा तस्यैव विचारस्य प्रस्तुतीकरणं वा अस्माभिः क्रियते। एवञ्च बेसिक रिसर्च अथवा फ्यू रिसर्च, अप्लैड रिसर्च, अनन्तरम् एक्शन रिसर्च इति सामान्यतः प्रकारत्रयं परिकल्प्यते। अन्तिमं भवति एक्शन रिसर्च इति क्रियात्मकम् अनुसन्धानम् इत्यपि उच्यते। इदं तु अनुसन्धानं माससाध्यं भवति। अस्माकम् अनुसन्धानं वर्षत्रयसाध्यं भवति। पूर्वजानाम् अनुसन्धानस्य मासस्य वा वर्षस्य वा दिनस्य वा कोऽपि सम्बन्धः नासीत्। तत्सर्वं विशुद्धम् आसीत्, कदापि भवितुमर्हति। ननादडक्कां नवपञ्चवारम् इति उच्यते किल। कथं तेषाम् अन्तर्दृष्टेः प्रभावेण तावन्ति शास्त्राणि रचितानि, किमपि काचित् दिव्यशक्तिरेव तत्र कारणं भवितुमर्हति। सामान्यैः मनुष्यैः यत् कार्यं कर्तुं न शक्यते तादृशं कार्यं पाणिनिपतञ्जलिप्रभृतिभिः अथवा जैमिनि बादरायणप्रभृतिभिः कृतं वर्तते। अन्यैः शास्त्रज्ञैरपि कपिलादिभिः शङ्कराचार्यादिभिः आचार्यैः अपि कृतमस्ति। वस्तुतः शङ्कराचार्याणां विषये वक्तव्यं चेत् वयं वदामः केन्द्रीयसंस्कृतविश्वविद्यालयः
मल्टी कैंपस अंतःपरिसरीय एकमेवाद्वितीयः विश्वविद्यालयः। वस्तुतः मल्टी डिसिप्लिनरी कॉन्सेप्ट शंकराचार्येणामेव वर्तते। पुरी, बदरी, शृंगगिरी एवं द्वारका इति चतस्रुषु दिक्षु चत्वारि पीठानि तैः प्रतिष्ठापितानि तन्नाम विद्यास्थानानि विश्वविद्यालयाः इति वा वक्तुं शक्यन्ते। तर्हि अस्माकं पूर्वजानां चिन्तनं तथा आसीत्। शास्त्रस्य वा विद्यायाः प्रसाराय अस्माकं पूर्वजैः अत्यन्तं विशिष्टं चिन्तनं कृतमासीत्। वरं दरिद्रः श्रुतिशास्त्रपाठको न चार्थयुक्तः श्रुतिशीलवर्जितः सुलोचन क्षीणपटोऽपि शोभते न नेत्रहीनः कनकाद्यलङ्कृतः। वैदिक लौकिक दर्शनवाङ्मयम् इति भवतां पाठ्यक्रमे कश्चन विषयः वर्तते। तर्हि वैदिकवाङ्मयस्य सर्वमपि अस्माकं यानि शास्त्राणि सन्ति वेदमूलजान्येव। अस्माकं सर्वेषामपि शास्त्राणां विशिष्य आस्तिकदर्शनानां मूलं भवति श्रुतिः। श्रुतिः एव प्रमाणं भवति। नावेदविन्मनुते तं बृहन्तम् इति तत्र श्रुतिः। न अवेदवित् यः वेदं न जानाति सः आध्यात्मिकं ज्ञानं सम्पादयितुं न प्रभवति इति श्रुतिवचनम्। अतः सः यः श्रुतिशास्त्रपाठकः वर्तते सः दरिद्रः चेदपि वरं, परन्तु श्रुतिशीलवर्जितः वेदाभ्यासरहितः शास्त्राध्ययनवर्जितः धनवान् चेदपि न शोभते। सुलोचनः क्षीणपटोऽपि शोभते। अत्यन्तं सामान्यं वस्त्रं धरति, परन्तु तस्य लोचनद्वयं सुन्दरं वर्तते। परन्तु नेत्रहीनः विविधैः अलङ्कारैः अलङ्कृतः चेदपि न शोभते इति उच्यते किल। तर्हि शास्त्रस्य, वेदस्य, शास्त्रस्य च महन् महत्त्वम् आसीत् अस्माकं प्राचीने वाङ्मये अथवा पुरा। अस्माकं सर्वेपि शास्त्रज्ञाः वेदशास्त्रपारगाः आसन्। सर्वेषु शास्त्रेषु तेषां गतिः आसीत्। तन्नाम मल्टी डिसिप्लिनरी स्टडी इति इदानीं यदुच्यते तत्तु प्राचीनकालेपि आसीत्। वयं यदि साहित्यशास्त्रीयाः तत्र शोधाध्येतारः सन्ति यत्र, तर्हि ते ज्ञातुं प्रभवन्ति रसगङ्गाधरस्य तत्र प्रथमानने आरम्भे एव पंडितराजः जगन्नाथः वक्ति श्रीमज्ञानेन्द्रभिक्षोरधिगत सकल ब्रह्म विद्या प्रपञ्चः काणादीराक्षपादीरपि गहनगिरो यो महेन्द्रादवेदीति। कथं पेरुभट्टः विभिन्नैः शास्त्रज्ञैः श्रुतिशास्त्रपारगैः विभिन्नानि शास्त्राणि अधिगतवान्, ततः स्वपितृपादानां माध्यमेनैव कथं मया शास्त्राणि अधीतानि इति तं वन्दे पेरुभट्टाख्यं लक्ष्मीकान्तं महागुरुम् इति। महागुरुः इति प्रयोगः तदानीम् आसीत्। गुरुः नाम एकशास्त्रज्ञः, महागुरुः इति ते सर्वशास्त्रज्ञः इति स्यात् प्रयोगः तदानीन्तनकाले अत्यन्तं प्रसिद्धः आसीत्। तर्हि वेदशब्दस्य अर्थः प्रायः सर्वैः विदन्ति, जानन्ति, विद्यन्ते, भवन्ति, विन्ते, विचारयति, विदन्ते, लभन्ते सर्वे मनुष्याः सत्त्वविद्यां यैर्येषु वा तथा विद्वांसश्च भवन्ति ते वेदाः इति। अपौरुषेयं वाक्यं वेदः इति। वेदस्य कर्ता इति कोऽपि नास्ति। मंत्रद्रष्टारः ऋषयः इति द्रष्टारः भवन्ति। अनन्तरं वेदस्य विभजनं व्यासेन कृतम् इति श्रूयते। एक अखण्डस्य वेदस्य विभजनं व्यासेन कृतम् इति श्रूयते। वेदं व्यस्यति पृथक् करोति इति वेदव्यासः। गुरुशिष्य परम्परायाम् इत्येव न अधुनापि वयम् एतत् द्रष्टुं शक्नुमः। अत्र एकः श्लोकः अस्ति, श्रूयते खलु? हरि ओम्। जी सर जी। गुरुशिष्य परम्परायाम् एषः श्लोकः अतीत्य बन्धून् अवलङ्घ्य मित्राण्याचार्यमागच्छति शिष्य दोषः बालं ह्यपत्यं गुरवे प्रदातुर्नैवापराधोस्ति पितुर्न मातुः। बाल्यावस्था में ही
गुरु के आश्रम में भेजा गया कोई छात्र यदि दूषित चरित्र वाला निकलता है तो उसमें गुरु का ही दोष गिना जाएगा, उसमें दोस्तों का या माता का या पिता का कोई अपराध नहीं माना जाएगा। अतीत्य बंधु नवलंघ्य मित्राण्य आचार्यमागच्छति शिष्य दोष। इदानीं तादृशी गुरु शिष्य परंपरा नास्ति इत्यतः यदि रिसर्च स्कॉलर इति यः भवति स तु किञ्चित् शिष्यस्य समीपवर्ती अथवा शिष्य शब्दस्य किं वक्तुं शक्यते किञ्चित् समीपे भवति। भवन्तः यस्य यस्य मार्गदर्शकस्य अधीने शोधकार्यं कुर्वन्ति तस्य शिष्याः भविष्यन्ति। इतः पूर्वं तथा न, भवन्तः सर्वेषाम् आचार्याणां शिष्याः आसन्, सर्वेषां विषये गौरवं भवति, परन्तु भवन्तः शासितुं योग्याः आसन् वा न वा इति तु यक्षप्रश्नायते, अयं प्रश्नः एव। तर्हि शासितुं योग्यः शिष्यः इति उच्यते। तर्हि यदि शासितुम् असमर्थो भवति गुरुः तर्हि लोकः अथवा समाजः तमेव निन्दति। शिष्यदोषः शिष्यदोषं गुरुर्वहेत्, शिष्यपापं गुरुर्वहेत् इति उच्यते किल। तर्हि मार्गदर्शकस्य यदि भवद्भिः क्रियमाणम् अनुसन्धानकार्यं यद्वा तद्वा भविष्यति तर्हि मार्गदर्शकस्यापि मानहानिः भविष्यति। अतः भवतां यत् कर्म वर्तते, भवन्तः अनुसन्धानकार्यं सम्पादयन्ति इत्युक्ते कस्यचित् निर्दिष्टस्य गुरोः अधीने स्थित्वा तस्य शिष्यत्वं स्वीकृत्य श्रद्धया गुरुम् अकोपयन् आपृच्छेत् इति, गुरुम् अकोपयन् आपृच्छेत् इति उच्यते। तर्हि गुरोः समीपे स्थित्वा यदा प्रश्नं करोति तदा गुरोः यथा गुरुः कुपितः न भवेत् तथा सः प्रश्नं कुर्यात्। अत एव उच्यते शासितुं योग्यः शिष्यः इति भवति। अन्तेवासी इत्यपि उच्यते। स्टूडेंट इति प्रयोगः इदानीं नास्ति, इदानीम् अस्ति स्टूडेंट इति प्रयोगः, पूर्वं तथा नासीत्। शिष्यः, अन्तेवासी, छात्रः, विद्यामर्थयति इति विद्यार्थी, शासितुं योग्यः शिष्यः, अन्ते वसति इति अन्तेवासी, छत्रं गुरोर्दोषाणाम् आवरणं छत्रम् उच्यते, छत्रं शीलम् अस्य अस्ति इति छात्रः। अत्यन्तं विशिष्टाः शब्दाः तस्मिन् सन्दर्भे आसन्। अतः एव स्वाभाविकरूपेण शिष्याः तत्र शोधकार्यं कुर्वन्ति स्म, गुरवः अपि मार्गदर्शकरूपेण स्वाभाविकरूपेण मार्गदर्शनं कुर्वन्ति स्म। अहं चिन्तयामि एतादृशी परंपरा अग्रेपि आसीत्। एतद्विषये काश्यां ये शास्त्राणि अधीतवन्तः ते एव वक्तुं प्रभवन्ति। क्रोडपत्राणि इति कानिचन विशिष्टानि पत्राणि शास्त्रेषु भवन्ति इति मया श्रुतं। कदाचित् त्रिपाठिवर्याः तद्विषये वक्तुं प्रभवन्ति। एतानि क्रोडपत्राणि अहं चिन्तयामि गुरुशिष्यपरम्परायाः द्योतकानि अद्यापि वर्तन्ते इति। अस्तु, तद्विषये ते एव अधिकृताः इत्यतः अहं तत्र चञ्चूप्रवेशं न करिष्यामि। एवञ्च गुरुशिष्यपरम्परा इति यदि वयम् अवलोकयितुं शक्नुमः इत्युक्ते प्रायः किञ्चिदिव अनुसन्धानकर्मणि वयं द्रष्टुं शक्नुमः। वयम् एकस्य मार्गदर्शकस्य अधीने स्थित्वा तस्य मार्गदर्शनं काले काले सम्प्राप्य वयम् अनुसन्धानकार्यं कुर्मः। यदि अस्माकं कर्मणि दोषः आगच्छति अथवा यद्वा तद्वा लिखति, प्रायः शास्त्रज्ञाः सौभाग्यं वर्तते अस्माकं त्रिपाठिसदृशाः न पश्यन्ति। यदि पश्यन्ति अद्यत्वे शिक्षाशास्त्रे ये शोधप्रबन्धाः भवन्ति तान् यदि एकवारं एतादृशाः वैयाकरणाः पश्यन्ति नूनं मूर्छिताः भविष्यन्ति। अतः ते न पश्यन्ति इति अस्माकं सौभाग्यम्। अतः लिङ्गविभक्तिवचनादिकं स्वयं योजनीयं भवति। तादृशाः उत्कृष्टाः शोधप्रबन्धाः लिख्यन्ते। संस्कृतेनैव लिख्यन्ते इति तु सत्यमेव, परन्तु तत्र संस्कृतानि पदानि भवन्ति वा न वा न जानामि। गारयति विज्ञापयति शास्त्ररहस्यम् इति गुरुः। यदा शिष्यः शासितुं योग्यः भवति तदानीमेव शास्त्ररहस्यं विज्ञापयति गुरुः। गीर्यते स्तूयते महत्त्वादिति गुरुः, कारयति विज्ञापयति शास्त्ररहस्यम् इति गुरुः। गिरति सिञ्चति ज्ञानवारिणा शिष्य हृदयक्षेत्रम् इति गुरुः। वीर्यते स्तूयते महत्त्वादिति गुरुः। एवं गुरुशब्दस्य गुरुशब्दः यथा प्रसिद्धः, यथा गुरुशब्दः अनेकार्थकः, तद्वदेव शिष्यः अथवा गुरुः टीचर् इत्यर्थे यावन्ति पदानि
एवमेव स्टूडेंट इत्यर्थे यावन्ति पदानि विशिष्टार्थद्योतकानि संस्कृतवाङ्मये वर्तन्ते तथा विशिष्टार्थद्योतकानि पदानि आङ्ग्लभाषायां वा अन्यभाषायां वा सुतरां न वर्तन्ते। यदि वर्तन्ते तानि इतः एव स्वीकृतानि इति। प्रादेशिकभाषास्वपि यानि पदानि वर्तन्ते तान्यपि संस्कृततः एव स्वीकृतानि, संस्कृतभाषातः एव स्वीकृतानि वर्तन्ते। अतः अस्य वैशिष्ट्यं भवति। वैदिकवाङ्मये तु गुरुशिष्यपरम्परायाः वैशिष्ट्यमासीत्। तत्र किमुच्यते, गुरुः यदि संश्लेषणात्मकम् अध्ययनं करोति चेत् शिष्यः विश्लेषणात्मकम् अध्ययनं करोति स्म। सूत्रकारः सूत्रं रचयति चेत् भाष्यकारः तस्यैव एनालिटिकल मेथड अथवा विश्लेषणात्मक विधिमाश्रित्य भाष्यं लिखति स्म। एवञ्च सूत्रकारस्य विरुद्धं गत्वा भाष्यकारः किमपि न लिखति स्म। सामान्यतः अपवादाः स्युः, परन्तु भाष्यकारः सूत्राणि आश्रित्य तस्यैव विस्तरेण व्याख्यां भाष्येषु सूत्रार्थो वर्ण्यते यत्र इति तत्र भाष्यस्य लक्षणमपि प्रायः सर्वेपि जानन्ति। एवं तादृशी परम्परा आसीत्, गुरुशिष्य परम्परा आसीत्। इदानीं तु शिक्षणाधिगम परम्परा इति उच्यते। शिक्षणं शिक्षकस्य कर्तव्यम्। अधिगमः अधिगन्ता इत्युक्ते लर्नर अथवा स्टूडेंट अथवा शिष्यः। शिक्षणाधिगम प्रक्रियायाः परम्परा नाम प्रक्रिया इति शब्दः इत्युच्यते। प्रक्रिया नाम प्रक्रमोपेता क्रिया प्रक्रिया। प्रक्रमः एकस्मात् तन्नाम एकस्मात् स्थानात् स्थानान्तरं प्रति गमनम् इति प्रोसेसस् इत्यर्थे प्रयोगः क्रियते। शिक्षणाधिगम प्रक्रियायाः केन्द्रबिन्दुः कः इत्युक्ते शिष्यः इति उच्यते। शिक्षणाधिगम प्रक्रियायाः सञ्चालकः इत्युक्ते शिक्षकः इति उच्यते। शिक्षणाधिगम प्रक्रियायाः प्रधानं केन्द्रम् इत्युक्ते विद्यालयः इति उच्यते। पूर्वं शिक्षणाधिगम प्रक्रियायाः केन्द्रबिन्दुः गुरुः आसीत्, सञ्चालकोऽपि शिष्यः गुरुरेव आसीत्। इदानीं किञ्चित् परिवर्तनं दृश्यते। शिक्षणाधिगम प्रक्रिया अथवा गुरुशिष्य परम्परायाः प्रधानं केन्द्रं नाम गुरुकुलम् आसीत्। अत्र चित्रेपि अस्ति, भवन्तः द्रष्टुं शक्नुवन्ति। वटवः सन्ति, गुरुरपि अस्ति। तर्हि तादृशी परम्परा अस्माकं पूर्वम् आसीत्। गुरु बुद्ध्यात्मनो नान्यत् सत्यं सत्यं वरानने तल्लाभार्थं प्रयत्नस्तु कर्तव्यश्च मनीषिभिः। गूढ़विद्या जगन्माया देहश्च अज्ञान संभवः विज्ञानं यत् प्रसादेन गुरुशब्देन कथ्यते। विज्ञानं तर्हि अज्ञानस्य निवारकः विज्ञानस्य प्रदायकः कः इत्युक्ते गुरुः एव। नवीना ज्ञान विज्ञाने मोक्षस्याधिगमः स्मृतः नवीना गुरु संबंधं मोक्षस्याधिगमः कुतः वा इति किमपि उच्यते। ज्ञान विज्ञानयोः प्रदायकः कः इत्युक्ते गुरुः इति। अज्ञानमूलहरणं जन्म कर्म निवारकं ज्ञान विज्ञान सिद्ध्यर्थं गुरुपादोदकं पिबेत् इति अस्माकं या प्राचीन परंपरा अस्ति सा गुरुशिष्य परंपरा इत्येव उच्यते। गुरुशिष्य परंपरायाम् अनुसंधान कार्यं स्वाभाविकमासीत्। गुरुशिष्य परंपरायां यदपि नूतनस्य सिद्धान्तस्य सूत्राणां वा ग्रन्थानां वा आविष्कारः अस्माकं पूर्वजैः कृतः तत् सर्वमपि स्वाभाविकमासीत्। इदानीम् अस्माभिः यदपि अनुसंधान कार्यं क्रियते, ग्रन्थाः लिख्यन्ते, तत् सर्वमपि नियन्त्रितं वर्तते, कंट्रोल्ड भवति, नेचुरल न भवति, प्राकृतिकं नास्ति। अस्माकं सर्वमपि कार्यं नियन्त्रितं भवति। अस्माकम् अनुसंधान कार्यं देशकाल परिस्थितिभिः बद्धं भवति। तेषां कार्यं तु मुक्तमासीत्। तत्र इदमेव अन्तरं भवति प्राचीन अनुसंधान कार्याणाम् अथवा प्राचीन परंपरायाः आधुनिक परंपरायाः इति अहम् एतावदेव उक्त्वा इतोपि बहु किञ्चित् वक्तव्यमस्ति। लौकिकानां हि साधूनाम् अर्थं वागनुवर्तते
ऋषीणां पुनराद्यानां वाचमर्तोऽनुधावति इति पूर्वजानां तादृशं सामर्थ्यमासीत्। अस्माकं तादृशं सामर्थ्यं नास्ति। सर्वज्ञानमयो हि सः इति उच्यते वेदस्य। तर्हि वेदज्ञानां तादृशं सामर्थ्यम् आसीत्। ते वास्तविकरूपेण आप्ताः अपि आसन् इत्यतः वैदिकवचनानि प्रमाणत्वेनापि स्वीक्रियन्ते। पुनः अन्यस्य प्रमाणस्य आवश्यकता तत्र नापेक्षिते। अन्यस्य प्रमाणस्य वेदस्य स्वतः प्रामाण्यत्वम् अभ्युपगम्यते इत्येतावदेव उक्त्वा अद्यतनं व्याख्यानम् अत्रैव परिसमापयामि।